बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते द्वादश स्कंधे अथ द्वितीयो अध्यायः। श्री शुक उवाच। ततश्चानुदिनं धर्मः सत्यं शौचं क्षमा दया कालेन बलिना राजन् नङ्क्षत्यायुर्बलं स्मृतिः वित्तमेव कलौ नृणां जन्माचारगुणोदयः धर्मान्यायव्यवस्थायां कारणं बलमेव हि दाम्पत्येऽभिरुचिर्हेतुर्मायैव व्यावहारिके स्त्रीत्वे पुंस्त्वे च हि रतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमख्याता वन्योन्यापत्तिकारणम् अवृत्त्या न्यायदौर्बल्यं पाण्डित्ये चापलं वचः अनाढ्यतैवा साधुत्वे दम्भ एव तु स्वीकार एव चोद्वाहे स्नानमेव प्रसाधनम् दूरे वार्ययनं तीर्थं लावण्यं केशधारणम् उदरं भरता स्वार्थः सत्यत्वे धार्ष्ट्यमेव हि दाक्ष्यं कुटुम्बभरणं यशोर्थे धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिराकीर्णे क्षितिमण्डले ब्रह्मविक्षत्रशूद्राणां यो बली भविता नृपः प्रजा हि लुब्धैराजन् यैर्निग्रहणैर्दस्युधर्मभिः आच्छिन्न दारद्रवीणा यास्यन्ति गिरिकाननं शाकमूलामिषच्छौद्र फलपुष्पाष्टिभोजनाः अनावृष्टया विनङ्क्ष्यन्ति दुर्भिक्षकरपीडिताः शीतवातातपप्रावृट् हिमैरन्योन्यतः प्रजाः क्षुत्रद्भ्यां व्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया 23 वर्षाणि परमायुः कलौ नृणां क्षीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदपथे नृणां पाखण्डप्रचुरे धर्मे दस्युप्रायेषु राजसु चौर्यान् रथवृथा हिंसान् अनावृत्तिषु वैनषु शूद्रप्रायेषु वर्णेषु छाग्प्रायासु धेनुषु ग्रहप्रायेष्वाश्रमेषु यौनप्रायेषु बन्धुषु अणुप्रायास्वौषधीषु समीप्रायेषु स्थाश्नुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलौ गतप्राये जने तु खरधर्मिणि धर्मत्राणाय सत्त्वेन भगवान् अवतरिष्यति चराचर गुरोर्विष्णोरीश्वरस्याखिलात्मनः धर्मत्राणाय साधूनां जन्मकर्मापनुत्तये शम्भलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशसः कल्किः प्रादुर्भविष्यति अश्वमासु गमारुह्य देवदत्तं जगत्पतिः असिना साधुदमन्मष्ट ऐश्वर्यगुणान्विताः विचरन्नासु नाक्षोण्यां हयेना प्रतिमद्युतिः नृपलिङ्गच्छदो दस्यून् कोटिशो निहनिष्यति
अथ तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेवाङ्गरागाति पुण्यगन्धानिलस्पृशां पौरजानपदानां वै हतेष्वखिलदस्युषु तेषां प्रजाविसर्गश्च स्थविष्ठः सम्भविष्यति वासुदेवे भगवती सत्त्वमूर्तौ हृदि स्थिते यदावतीर्णो भगवान् कल्किर्धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजासूतिश्च सात्विकी यदा चन्द्रश्च सूर्यश्च तथा तिष्य बृहस्पति एकराशौ समेष्यन्ति तदा भवति तत्कृतं येति तावर्तमाना ये भविष्यन्ति च पार्थिवाः ते त उद्देशितः प्रोक्ता वंशीयाः सोमसूर्ययोः आरभ्य भवतो जन्म यावन्नन्दाभिषेचनम् एतद्वर्षसहस्रं तु 115 सप्तऋषीणां तु यौ पूर्वौ दृश्येते उदितौ दिवि तयोस्तु मध्ये नक्षत्रं दृश्यते यत्समं निशि तेनैत ऋषयो युक्ताः तिष्ठन्त्यब्दशतं नृणां ते त्वदीये द्विजाः काले अधुना चाश्रिता मघाः विष्णुर्भगवतो भानुः कृष्णाख्योऽसौ दिवं गतः तदा विशत्कलिर्लोकं पापे यद्रमते जनः यावत् सपादपद्माभ्यां स्पृशन्नास्ते रमापतिः तावत् कलिर्वै पृथिवीं पराक्रान्तुं च नाशकत् यदा देवर्षयः 7 मघासु विचरन्ति तदा प्रवृत्तस्तु कलिर्द्वादशाब्दशतात्मकः यदा मघाभ्यो यास्यन्ति पूर्वाषाढां महर्षयः तदानन्दात् प्रवृत्तेष कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातस्तस्मिन्नेव तदाहनि प्रतिपन्नं कलियुगम् इति प्राहुः पुराविदः दिव्याब्दानां सहस्रान्ते चतुर्थे तु पुनः कृतं भविष्यति यदा नृणां मन आत्मप्रकाशकम् इत्येष मानवो वंशो यथा सांख्यायते भुवि तथा विट्शूद्रविप्राणां तास्तागेया युगे युगे एतेषां नामलिङ्गानां पुरुषाणां महात्मनां कथामात्रावशिष्टानां कीर्तिरेव स्थिता भुवि देवापि सन्तनोर्भ्राता मरुश्चेक्ष्वाकुवंशजः कलापग्राम आशाते महायोगबलान्वितौ ताविहैत्य कलेरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववत् प्रथयिष्यतः कृतं त्रेताद्वापरं च कलिश्चेति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन्नेते मया प्रोक्ता नरदेवास्तथा परे भूमौ ममत्वं कृत्वान्ते हित्वे मां निधनं गताः क्रमिविड्भस्मसज्ञान्ते राजनाम्नोऽपि यस्य च भूतधृक् तत्कृते स्वार्थं किं वेद निरयो यतः कथं सेयं खण्डा भूः पूर्वै मे पुरुषैर्धृता मत्पुत्रस्य च पौत्रस्य मत्पूर्वा वंशजस्य वा तेजोवन्नमयं कायं गृहीत्वात्म
मत्तया बुधा महीममतया चोभौ हित्वान्ते दर्शनं गताः। ये भूपतयो राजन् भुञ्जन्ति भुवमोजसा कालेन ते कृताः सर्वे कथामात्राः कथासुचा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 2 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 3 अध्यायः। श्री शुक उवाच दृष्ट्वात्मनिजये व्यग्रान् नृपान् हसति भूरियम् अहो मा विजिगीषन्ति मृत्योः क्रीडनका नृपाः। काम एष नरेन्द्राणां मोघः स्याद्विदुषामपि येन फेनोपमे पिण्डे येति विश्रम्भिता नृपाः। पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रिणः ततः सचिव पौराप्त करीन्द्रानस्य कंटकान् एवं क्रमेण जेष्यामः पृथिवीं सागरमेखलाम् इत्याशाबद्ध हृदया न पश्यन्तन्ति केन्तकम्। समुद्रावरणं जित्वा मां विसन्त्यब्धिमोजसा कियदात्मजयस्यैतन्मुक्तिरात्मजये फलं यां विसृज्यैव मनवश् तत्सुताश्च कुरुद्वः गता यथा गतं युद्धे तां मां जेष्यन्ति बुद्धयः। मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते ह्यश्रुतां राज्ये ममतावद्धचेतसाम्। ममैवेयं महीकृतश्ना नतिमूढेति वादिनः स्पर्धमाना मिथो घ्नन्ति म्रियन्ते मत्कृते नृपाः। पृथुः पुरुरुवा गान्धिर्नहुषो भरतोऽर्जुनः मान्धाता सगरो रामः खट्वाङ्गो धुन्धुहा रघुः तृणबिन्दुर्ययातिश्च शरयातिः शान्तनुर्गयः भगीरथः कुवलयाश्वः ककुत्स्थो नैषधो नृगः। हिरण्यकशिप उर्वृत्रो रावणो लोकरावणः नमुचिः संवरो भौमो हिरण्याक्षोऽथ तारकः। अन्ये च बहवो दैत्या राजानो ये महेश्वराः सर्वे सर्वविदः शूराः सर्वे सर्वजितो जिताः। ममतां मय्यवर्तन्त कृतोच्चैर्मर्त्यधर्मिणः कथावशेषः कालेन ह्यकृतार्थाः कृता विभो। कथा इमास्ते कथिता महीयसां विताय लोकेषु यशः परेयुषां विज्ञानवैराग्य विवक्षया विभो बचो विभूतिर्न तु पारमार्थ्यम्। यस्तुत्तम श्लोकगुणानुवादः संगीयते भीक्षण ममङ्गलघ्नः तमेव नित्यं शृणुयाद भीक्षणं कृष्णे मलां भक्तिं भीप्समानः। श्री राजोवाच केनोपायेन भगवन् कलेर्दोषान् कलौ जनाः विधमिस्त्यन्युपचितास्तन्मे ब्रूहि यथा मुने। युगानि युगधर्माश्च मानं प्रलयकल्पयोः कालस्येश्वररूपस्य गतिं विष्णोर्महात्मनः। श्री शुक उवाच कृते प्रवर्तते धर्मश्चतुष्पात् जनैर्धृतः सत्यं दया तपोदानं
इति पादा विभुर्नृप सन्तुष्टाः करुणामैत्राः शान्ता दान्तस्तितिक्षवः आत्मा रामाः सन्दृशः प्रायसहस्रमणा जनाः त्रेतायां धर्मपादानां तुर्यांशो हीयते शनैः अधर्मपादैरनृत हिंसा सन्तोषविग्रहैः तदा क्रिया तपोनिष्ठा नातिहिंसा न लम्पटाः त्रैवर्गिकास्त्रयीवृद्धा वर्णा ब्रह्मोत्तरा नृप तपः सत्यदया दानेशवर्धं हृषति द्वापरे हिंसास्तुष्टैर्निर्दोषद्वेषैर्धर्मस्य अधर्मस्याधर्मलक्षणैः यशस्विनो महाशालाः स्वाध्यायाध्ययने रताः आढ्याः कुटुम्बिनो हृष्टा वर्णाच्छत्रद्विजोत्तराः कलौ तु धर्महेतूनां तुर्यांशो धर्महेतुभिः एधमानैः क्षीयमाणो यन्तेषोऽपि विनङ्क्ष्यति तस्मिन् लुब्धा दुराचारा निर्दयाः शुष्कवैरिणः दुर्भगा भूरितर्षाश्च शूद्रदासोत्तराः प्रजाः सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसञ्चोदितास्ते वै परिवर्तन्त आत्मनि प्रभवन्ति यदा सत्त्वे मनोबुद्धीन्द्रियाणि च तदा कृतयुगं वेद्यात् अज्ञाने तपसि यद्रुचिः यदा धर्मार्थकामेषु भक्तिर्भवति देहिनां तदा त्रेता रजोवृत्तिरिति जानीह बुद्धिमन् यदा लोभस्तु सन्तोषो मानो दम्भोऽथ मत्सरः कर्मणां चापि काम्यानां द्वापरं तद् रजस्तमः यदा मायानृतं तन्द्रा निद्रा हिंसा विषादनं शोको मोहो भयं दैन्यं सकालस्तामसः स्मृतः यस्मात् क्षुद्रदृशो मर्त्याः क्षुद्रभाग्या महाशनाः कामिनो वित्तहीनाश्च स्वैरिण्यश्च स्त्रियो सतीः दस्युत्कृष्टा जनपदा वेदाः पाखण्डदूषिताः राजानश्च प्रजाभक्षाः शिष्णोदर्परा द्विजाः अव्रतावटवो शौचा भिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामवासा न्यासिनोऽर्थलोलुपाः ह्रस्वकाया महाहारा भूर्यपत्यागतः ह्रियः शश्वत्कटुकभाषिण्यश्चौर्यमायोरुहसाहसाः प्रणश्यन्ति वै क्षुद्राः किराटाः कूटकारिणः अनापद्यपि मन्स्यन्ते वार्तां साधु जुगुप्सिताम् पतिं त्यक्ष्यन्ति निर्द्रव्यं भृत्या अव्यखिलोत्तमं भृत्यं विपन्नं पतयः कौलं गाश्चापयशस्विनी पितृभ्रातृसुहृज्ञातीन् हित्वा सौरतसौहृदाः ननान्द्रश्यालसंवादा दीनाः स्त्रीणाः कलौ नराः शूद्राः प्रतिग्रहीष्यन्ति तपोवेशोपजीविनः धर्मं वक्ष्यन्ते धर्मज्ञा अधिरुहोत्तम आसनं नित्यम् उद्विग्नमनसो दुर्भिक्षकर्कर्षिताः निरन्ये भूतले राजन् ननावृष्टिभयातुराः वासोन्नापानशयन व्यवाय
व्यवाय स्नानभूषणैः हीनाः पिशाच सन्दर्शाः भविष्यन्ति कलौ प्रजाः कलौ काकिणिकेऽप्यर्थे विग्रह्य त्यक्तसौहृदाः त्यक्ष्यन्ति चाप्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजाः स्थविरौ पितरावपि पुत्रान् सर्वार्थकुशलान् क्षुद्राः शिष्णोदरं भराः कलौ न राजन् जगतां परं गुरुं त्रिलोकनाथान् तपादपङ्कजं प्रायेण मर्त्या भगवन्तमच्युतं यक्ष्यन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाण आतुरः पतन् स्खलन् वा विवशो गृह्णन् पुमान् विमुक्तकर्मार्गल उत्तमां गतिं प्राप्नोति यक्ष्यन्ति न तं कलौ जनाः पुंसां कलिकृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति चित्तस्थो भगवान् पुरुषोत्तमः श्रुतः संकीर्तितो ध्यातः पूजितश्चादृतोऽपि वा नृणां धुनोति भगवान् हृतस्थो जन्मायुताशुभं यथा हेम्नि स्थितो वह्निर्दुर्वणं ह्यन्ति धातुजम् एवमात्मगतो योगिनामशुभाशयम् एवम् आत्मगतो विष्णुर्योगिनामशुभाशयम् विद्यातपः प्राणनिरोध मैत्री तीर्थाभिषेक व्रतदान जप्यैः नात्यन्त शुद्धिं लभतेन्तरात्मा यथा हृदिस्थे भगवन्त्यनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमाणो ह्यवहितस्ततो यासि परां गतिं म्रियमाणैरभिध्येयो भगवान् परमेश्वरः आत्मभावं न्यत्यङ्ग सर्वात्मा सर्वसंश्रयः कलिर्दोषनिधे राजन् नस्ति हेको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्ग परं व्रजेत् कृते यद् ध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरि कीर्तनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे तृतीयो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।